कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमः शम्भवे नमयो भवे नमः शङ्करा उर्वारुकमिव बन्धनाद्योमुक्तोर्श्रियमामृतादो धान्ययशसाः मुक्तवे स्वाहा अन्येनाप्यासमुद्राव्यमुद्रावासवाय समाब्जमवाप्नोति एवं वेद इत्युपनिषदो भवतो सहन पुनक्तो। आवृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्सु नः, स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं। शं नो अस्तु द्विपदे, शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं मुदामृतत्वशेषानः यदन्येनातिरोहति। एतावानस्य महिमा अतो जायागुः स पूरुषः। पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि। त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः। ततो विश्वं चक्रामतो शासनानशने अपि। तस्माद्विराड जायत, विराजो अधिपूरुषः स जातो अत्यरिच्यत। तत्समिदः कृताः देवा यद्यज्ञं तन्वानाः नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमग्रतः। तेन देवा यजन्त साज्यारसयच्च ये। तस्माज्जज्ञा सर्वहुतः न सस्सामानि जिज्ञिरे। चन्द्रावयः एके चोपयातत गावो हजिज्ञिरे। तस्मादो ज्ञाता जावयः यत्पुरुषं विदधुः कथिता विकल्पयन् मुखं किम जातः। चक्षो सूर्यो अजायत मुखादीन्द्रच्चाग्निश्च प्राणात् भूमिर्देश श्रोत्रादो विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। तेह नाकं महिमानसदन्ते। तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात्। सर्वान् विद्वानमृतैः भवति नान्यः देवेभ्यो जातः। नमो रुषाय ब्राह्मये। रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्। यस्तैवं ब्राह्मणो विद्यातो तस्य देवा असन्वसे। ईज्यते लक्ष्मी च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि रुषेभ्यः। ऊर्ध्वं जिगातु भेषजं। शं नो अस्तु द्विपदे, शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। देवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रमदनाय नमो नमः सर्वभूतपदमानन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वे ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो। त्रे शिवकेशवदेवताभ्यो नमो नमः। एकादशि पर्वकाले पयादि पञ्चामृताभिषेकन स्नानानन्तरेण शुद्धोदक स्नानं।